श्रीदेवी श्री, श्री गणेशाय नमः ॐ आदिशक्तये नमः ॐ महादेव्यै नमः ॐ अम्बिकायै नमः ॐ परमेश्वर्यै नमः ॐ ईश्वर्यै नमः ॐ अनैश्वर्यै नमः ॐ योगिन्यै नमः ॐ सर्वभूतेश्वर्यै नमः ॐ जयायै नमः ॐ विजयायै नमः ॐ जयन्त्यै नमः ॐ शाम्भव्यये नमः ॐ शान्त्य नमः ॐ ब्राह्म्यै नमः ॐ ब्रह्माण्डधारिण्यै नमः ॐ महारूपायै नमः ॐ महामायायै नमः ॐ माहेश्वर्यै नमः ॐ लोकरक्षिण्यै नमः ॐ दुर्गायै नमः ॐ दुर्गपारायै नमः ॐ भक्तचिन्तामन्य नमः ॐ भूत्यै नमः ॐ सिद्धये नमः ॐ मूर्त्यै नमः ॐ सर्वसिद्धिप्रदायै नमः ॐ मन्त्रमूर्त्यै नमः ॐ महाकाल्यय नमः ॐ सर्वमूर्तिस्वरूपिण्यय नमः ॐ वेदमूर्त्यय नमः ॐ वेदभूत्यै नमः ॐ वेदान्ताय नमः ॐ व्यवहारिण्यै नमः ॐ अनघाय नमः ॐ भगवत्यै नमः ॐ रौद्राय नमः ॐ रुद्रस्वरूपिण्यै नमः ॐ नारायण्यै नमः ॐ नारसिंह्यै नमः ॐ नागयज्ञोपवीतिन्यै नमः ॐ शङ्खचक्रगदाधारिण्यै नमः ॐ जटामुकुटशोभिन्यै नमः ॐ अप्रमाणाय नमः ॐ प्रमाणाय नमः ॐ आदिमध्यावसानाय नमः ॐ पुण्यदाय नमः ॐ पुण्योपचारिण्यै नमः ॐ पुण्यकीर्त्यै नमः ॐ स्तुताय नमः ॐ विशालाक्ष्यै नमः ॐ गम्भीराय नमः ॐ रूपान्विताय नमः ॐ कालरात्र्यै नमः ॐ अनल्पसिद्ध्यय नमः ॐ कमलायै नमः ॐ पद्मवासिन्यै नमः ॐ महासरस्वत्यै नमः ॐ मनःसिद्धाय नमः ॐ मनोयोगिन्यै नमः ॐ मातङ्गय नमः ॐ चण्डमुण्डचारिण्यै नमः ॐ दैत्यदानववासिन्यै नमः ॐ मेघज्योतिषायै नमः ॐ परं ज्योतिषाय नमः ॐ आत्मज्योतिषाय नमः ॐ सर्वज्योतिस्वरूपिण्यै नमः ॐ सहस्रमूर्त्यये नमः ॐ सर्वाण्यै नमः ॐ सूर्यमूर्तिस्वरूपिण्यै नमः ॐ आयुर्लक्ष्म्यै नमः ॐ विद्यालक्ष्म्यै नमः ॐ सर्वलक्ष्मीप्रदाय नमः ॐ विचक्षणाय नमः ॐ क्षीरार्णववासिन्यै नमः ॐ वागीश्वर्यये नमः ॐ वाक्सिद्ध्यै नमः ॐ अज्ञानज्ञानगोचराय नमः ॐ बलायै नमः ॐ परमकल्याण्ये नमः ॐ भानुमण्डलवासिन्यै नमः ॐ अव्यक्तायै नमः ॐ व्यक्तरूपायै नमः ॐ अव्यक्तरूपायै नमः ॐ अनन्तायै नमः ॐ चन्द्राय नमः ॐ चन्द्रमण्डलवासिन्यै नमः ॐ चन्द्रमण्डलमण्डिताय नमः ॐ भैरव्यै नमः ॐ परमानन्दाय नमः ॐ शिवाय नमः ॐ अपराजिताय नमः ॐ ज्ञानप्राप्त्यै नमः ॐ ज्ञानवक्त्यै नमः ॐ ज्ञानमूर्त्यै नमः ॐ कलावत्यै नमः ॐ श्मशानवासिन्यै नमः ॐ मात्रे नमः ॐ परमकल्पिन्यै नमः ॐ घोषवत्यै नमः ॐ दारिद्र्यहारिण्यै नमः ॐ शिवतेजोमुख्यै नमः ॐ विष्णुवल्लभायै नमः ॐ केशविभूषितायै नमः ॐ कुर्माय नमः ॐ महिषासुरघातिन्यै नमः ॐ सर्वरक्षाय नमः ॐ महाकाल्यय नमः ॐ महालक्ष्म्यै नमः इति श्रीदेवी अष्टोत्तरशतनामावलिः सम्पूर्णं श्रीकुलदेवतार्पणमस्तु